हरिः ओम्। जातवेदसे सुनवाम सोममराति यतो निदहाति वेदः कनः पर्षदति दुर्गाणि विश्वानावेव सिन्धुम् दुरितात्यग्निः तामग्निवर्णान् तपसा ज्वलन्तीम् वैरोचनीम् कर्मफलेषु जुष्टाम् दुर्गाम् देवीगुम् शरणमहम् प्रपद्ये सुतरसितरसे नमः। अग्ने त्वम् पारयानव्यो अस्मान् स्वस्तिभिरति दुर्गाणि विश्वा ओश्च पृथ्वी बहुला न उर्वे भवातोकायतनयाय शय्योः विश्वानिनो दुर्गः जातवेदसिन्धुन्ननावादुरितातिपर्षि अग्ने अत्रिवन्मनसा गृणानोऽस्माकम् बोध्यविता तनूनाम् ऋतनाजितगम् सहमानमुग्रमग्निगम् हुवेम परमात् सदस्तात् तनः पर्षदति दुर्गाणि विश्वाक्षामद्देवो अतिदुरितात्यग्निः तत्नोषि कमेढ्यो अध्वरेषु सनात्यहोतानव्यश्च सत्ति स्वाञ्चाग्ने तनुवम् पिप्रयस्वास्मभ्यम् च सौभगमायजस्व गोभिर्जुष्टमयुजो निषिक्तम् तवेन्द्र विष्णोरनुसञ्चरेम नाकस्य पृष्ठमभिसंवसानो वैष्णवीम् लोक इममादयन्ताम्। ॐ कात्यायनाय विद्महे कन्याकुमारि धीमहि तन्नो दुर्गे प्रचोदयात्।